ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसुः परेण नाकं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थः सन्न्यासयोगाद्यतया शुद्धसत्त्वा आह ते ब्रह्मलोके तु परान्तकाले परामृताः परिमुच्यन्ति सर्वे दह्रं विपापं परमेश्मभूतं यः पुण्डरीकं पुरमध्यसग्रस्तं तत्रापि दह्रं गगनं विशोकं तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः। ॐ शान्ति शान्ति शान्तिः।